श्री अथ शाब्दिकवचपाठप्रारम्भ ॐ सर्वविघ्ननाशाय सर्वरिष्टनिवारणाय सर्वसौख्यप्रदाय बालानां बुद्धिप्रदाय नानाप्रकारकधनवाहन भूमिप्रदाय मनोवाञ्चितफलप्रदाय रक्षा कुरु कुरु स्वाहा ॐ गुरुवे नमः ॐ श्रीकृष्णाय नमः ॐ बलभद्राय नमः ॐ श्रीरामाय नमः ॐ हनुमन्ते नमः ॐ शिवाय नमः ॐ जगन्नाथाय नमः रायणाय नमः ॐ दुर्गादेव नमः ॐ सूर्याय नमः ॐ चन्द्राय नमः ॐ भोमाय नमः ॐ बुधाय नमः ॐ गुरवे नमः ॐ भृगवे नमः शनेश्वराय नमः ॐ रामे नमः ॐ पृच्छनायकाय नमः ॐ नवग्रहरक्षा कुरु कुरु नमः ॐ मेरहरिहरादये एव दष्टवा दष्टिषु तेषु हृदयत्वयितोषमेति की वीक्षितेन भवता भुवि एन् नान्यं क्वचित् मनोहरति नाथ भवान् तैः ॐ नमः विजय अपराजित भद्रं भद्रं कुरु कुरु स्वाहा ॐ भू भुवः स्वाहा तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि दियो योनं प्रचोदयात् सर्वविघ्नशान्तिं कुरु कुरु स्वाहा ॐ ऐं ह्रीः भैरवाय आपद्विद्वर्णाय महानमस्याय स्वरूपाय दीर्घारिष्टविनाशय विनाशय भोगप्रदाय मम सर्वारिष्टहन हन पच पच हर हर कच कच राजद्वारे जय कुरु कुरु व्यवहारे लाभवर्धय वर्धये शत्रुविनाशय विनाशय विना प्रत्ययोगनिवारे निवारे, निवारे सन्त्यपति कुरु कुरु पूर्ण आयुर् कुरु कुरु श्रीप्राप्ति कुरु कुरु हुं फट् स्वाहा ॐ नमो भगवते वासुदेवाय नमः ॐ नमो भगवते विश्वमूर्तये नारायणाय श्रीपुरुषोत्तमाय रक्ष रक्ष युष्मदधीन प्रत्यक्षपरोक्ष वा अजीर्ण पच पच विश्वमूर्तय एकाहि व्याहिकं त्राहिकं चातुर्थिकं ज्वरं नाशय नाशय चतुर्धिक्कान्त्वान् अष्टादशक्षयरोगान् अष्टादशपुष्टान् खनहनं सर्वदोषान् भञ्जय भञ्जय तत्सर्वनाशय नाशय शोषय शोषय आकर्षय आकर्षय मां शत्रु मारय मारय उच्चाटय उच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विज्ञानं हन् हन् दह दह पच पच मत् मत् विध्वंस विध्वंसे विद्रावय विद्रावय चक्र गृहित्वा शीघ्रमागच्छागच्छ चक्रेन् हन् हन् परविद्या छेदय छेदय चतुर्षिति चेतकान् विस्फोटय नाशय नाशय बाह्यन्त सर्पसिंहव्याघ्राद्विपदचतुष्पदान् अप्रैबाह्यन्तव्यकान् अन्यानपि कचित् देशकालस्थान् सर्वान् हं हं विषंमेघनदीं पार्वतादीन् अष्टव्याधीन् सर्वस्थानानि रात्रिदीन् पथगचोरान् वशमानय मानय सर्वोपद्रमान् नाशय नाशय परसैन्यविदारय विदारय परचक्रनिवारे निवारय दह, दह दह रक्षा कुरु कुरु ॐ नमो भगवते ॐ नमो नारायणं हुं फट् स्वाहा ठन् ठा ॐ भ्रान्धी हृदये एषा विद्या महान्मानि पुरा दत्ता शतक्रतो असुरान् हन्तु हत्वा तान् सर्वास्य बलिदानवान् यः पुमाङ्गपट्टे नित्यं वैष्णविनियतात्मवान् तस्य सर्वान् हिंसति यस्यात् दुष्टिगन्तविषम् अन्यदुष्टिविषं चैव न सङ्ग्रामे उत्पात शमनी स्वयं जायते तस्य परं नात्र संशया हूते सद्यो जयस्तस्य विघ्नतस्य न जायते किमत्र बहुनोक्तेन नात्र संदेहो नान्यथा नान्यथानन्दित भवेत् गृहीतो यदि वा यज्ञबालानां विविधैरपि शीतचोष्णता उष्णशीतमयो भवेता नान्यथा श्रुतये विद्याय पठेत् कथिता मया कूर्जपत्रे लिखेन्न्यत्र गौरोचन्मये च इमा विद्याशिरो बध्ना तत्सर्वरक्षा करोतु मे पुरुषस्थात्वा नार्याहस्ते बद्ध्वा विचक्षणा विद्रवती प्रणश्यन्ति धर्मस्तिष्ठति नित्यशा सर्वशत्रुभयं शीघ्रं ते च पलायिता ॐ ऐं ह्रीं क्लीं श्रीं भुवनेश्वरे श्रीं ॐ भैरवाय नमो नमः अथ श्रीमातङ्गिभेदाद्वैभीक्षाक्षरो मन्त्रः सम्मुख्याय स्वाहात वा हरि ॐ चिष्टदेवे नमः डाकिनी देव्ये महापिशाचिनी ॐ ऐं ह्रीं ठां ठां विशन् ॐ चक्रीधरायाम् अहं रक्षा कुरु कुरु सर्वबाधाहरिणीं देव्ये नमो नमः सर्वप्रकारबाधाशमन् अरिष्टनिवारं कुरु फट् श्रीं ॐ देव्ये ह्रीं ठं स्वाहा शीघ्र अरिष्टनिवारं कुरु देवी शाबरी क्रीम खं स्वाहा माया भेदय पूर्ण आयुर् कुरु कुरु हेमवतीमूलरक्षं कुरु चामुण्डाय देव्येन महा शीघ्रविघ्ननिवारन् सर्ववायु कफपित्तरक्षां कुरु घातय जादू टोन कुरु सती सरस्वती चंडिका देवे गल विस्फुटका विक्षिप्त क्षमन कुरु महाजर रक्ष स्वाहा सामग्री भोग सत्युसे दिवसे देहि रक्षा करू कु क्षे अरिष्ट निवारय दिवसे दिवसे दुःखहरन् कार्य कार्यसिद्धि कुरु कुरु हरि ओं श्रीरामचन्द्राय नमः हरि ओं भू भुवः स्वाहा चन्द्रतारानवग्रह शेषनागपृथ्वी देवे आकाशनिवासिनी सर्वरिष्टशमन् कुरु स्वाहा आयुरारोग्यमैश्वर्य वित्तज्ञानयशोबलं नाभिमात्रे जले स्थित्वा सहस्रपरिसङ्ख्यया जपे तत्कवच मिन्ननित्यवाचा सिद्धिर्भवेत्तत् अनेकविधिन्ना भक्त्या कवसिद्धति जायते शतमावतदिस् मुच्यते नात्र संशया सर्वव्याधिभयस्थाने मनसास्य तु चिन्तनं राजानवश्यता यति सर्वकामार्थसिद्धये अनेन यथा यथाशक्तिपाठेन शाब्देवी प्रीयता मम सर्वसङ्कटनाश शाब्चं सम्पूर्णम्